नमो नमः श्वभ्यश्वपतिभ्यश्चो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पुष्पतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च पुरस्संगे च नमो घोष्ट्याय च द्राक्षाय च शतधन्वने च नमो गिरिशाय च शुभविष्टाय च नमो मेढुत्तमाय च शमदे च नमो हृत्वाय च वामनाय च नमो बृहदे च वर्षीयते च नमो वृद्धाय च संवर्धने च नमो गिरिजाय च प्रथमाय च नमः आशवेनाय च नमः शीघ्राय च शीभ्याय च नमो ऊर्म्याय च वसन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो यज्ञाय च बुद्धिजाय च नमः सोऽभ्याय च प्रदसरिजाय च नमो याम्याय च क्षेम्याय च नमो उरवर्याय च खिल्नाय च नमः श्लोक्याय च वसान्याय च नमो विन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोचिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रखिताय च नमो निषङ्गणे च नमस्तीक्ष्णे शवे च कथने च नमस्तागधाय च सुधन्वने च नमस्पृत्याय च बुद्ध्याय च नमः काट्याय च सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च विड्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः गीध्रजाय च दुप्ताय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीगसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मगस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाभ्याय च नमः चक्राय च भेन्याय च नमः सकत्याय च प्रभाग्याय च नमः गिरिण्याय च प्रपथ्याय च नमः कुंशलाय च क्षगणाय च नमः वर्धने च पुलस्तये च नमो गोष्ठाय च कृत्याय च नमः कल्पाय च केक्याय च नमः काट्याय च कक्वरेक्षाय च नमो हृदयाय च निवेष्ट्याय च नमः